श्रीसिद्धलक्ष्मीस्तोत्रम्। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा नवमं खड्गिनी प्रोक्ता दशमं चैव देविका एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं। सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा, नवमं खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी, ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा, नवमं खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी, ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा नवमं खड्गिनी प्रोक्ता दशमं चैव देविका एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययं मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी। भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा, नवमं खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी, ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा, नवमं खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी, ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययम्। विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम् अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम् ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा नवमं खड्गिनी प्रोक्ता दशमं चैव देविका एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम् अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम् ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकम्। पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा, नवमं खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी, ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा, नवमं खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी, ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं। तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी द्वितीयं वैष्णवी तथा तृतीयं कमला प्रोक्ता चतुर्थं सुन्दरी तथा पञ्चमं विष्णुशक्तिश्च षष्ठं कात्यायनी तथा वाराही सप्तमं चैव ह्यष्टमं हरिवल्लभा नवमं खड्गिनी प्रोक्ता दशमं चैव देविका एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी। ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखीं त्रिनेत्रां खड्गत्रिशूल पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजःपुञ्जधरीं श्रेष्ठां ध्यायेद्बालकुमारिकाम्। ओङ्कारं लक्ष्मीरूपं तु विष्णुं वाग्भवमव्ययं विष्णुमानन्दमव्यक्तं ह्रीङ्कारं बीजरूपिणीं क्लीं अमृतानन्दिनीं भद्रां सत्यानन्ददायिनीं श्रीं दैत्यशमनीं शक्तिं मालिनीं शत्रुमर्दिनीं तेजः प्रकाशिनीं देवीं वरदां शुभकारिणीं ब्राह्मीं च वैष्णवीं रौद्रीं कालिकारूपशोभिनीम्। अकारे लक्ष्मीरूपं तु उकारे विष्णुमव्ययम् मकारः पुरुषो व्यक्तो देवी प्रणव उच्यते। सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरं सूक्ष्मं ब्रह्मरूपव्यवस्थितम्। ओङ्कारं परमानन्दं सदैव सुरसुन्दरीं सिद्धलक्ष्मी मोक्षलक्ष्मी आद्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं सिद्धं सर्वबुद्धिप्रदायकं सौभाग्यामृता कमला सत्यलक्ष्मी नमोऽस्तु ते। श्रीङ्कारं परमं शुद्धं परमैश्वर्यदायकं कमलाधनदा लक्ष्मी भोगलक्ष्मी नमोऽस्तु ते। क्लीङ्कारं कामरूपिण्यं कामनापरिपूर्तिदं चपला चञ्चला लक्ष्मी कात्यायनी नमोऽस्तु ते। श्रीङ्कारं सिद्धिरूपिण्यं सर्वसिद्धिप्रदायकं पद्माननां जगन्मात्रे अष्टलक्ष्मी नमोऽस्तु ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। प्रथमं त्र्यम्बका गौरी, द्वितीयं वैष्णवी तथा, तृतीयं कमला प्रोक्ता, चतुर्थं सुन्दरी तथा, पञ्चमं विष्णुशक्तिश्च, षष्ठं कात्यायनी तथा, वाराही सप्तमं चैव, ह्यष्टमं हरिवल्लभा, नवमं खड्गिनी प्रोक्ता, दशमं चैव देविका, एकादशं सिद्धलक्ष्मीर्द्वादशं हंसवाहिनी। इति श्री सिद्धलक्ष्मीस्तोत्रं सम्पूर्णम्।